श्रीगणपतिमन्त्रस्तोत्रम्। उत्तालक उवाच। शृणु पुत्र महाभाग, योगशान्तिप्रदायकम्, येन त्वं सर्वयोगज्ञो ब्रह्मभूतो भविष्यसि। चित्तं पञ्चविधं प्रोक्तं, क्षिप्तं मूढं महामते, विक्षिप्तं च तथैकाग्रं, निरोधं भूमिसंज्ञकम्। तत्र प्रकाशकर्तासौ चिन्तामणिहृदि स्थितः, साक्षात् योगीशयोगज्ञर्लभ्यते भूमिनाशनात्। चित्तरूपा स्वयं बुद्धिश, चित्तभ्रान्तिकरी मता, सिद्धिर्माया गणेशस्य, मायाखेलक उच्यते। अतो गणेशमन्त्रेण गणेशं भज पुत्रक, तेन त्वं ब्रह्मभूतस्त्वं शान्तियोगमवाप्स्यसि। इत्युक्त्वा गणराजस्य ददौ मन्त्रं तथारुणिः, एकाक्षरं स्वपुत्राय धनादिभ्यः सुसंयुतं। तेन तं साधयति येन गणेशं सर्वसिद्धिदं, क्रमेण शान्तिमापन्नो योगिवन्द्यो भवततः। श्रीगणपतिमन्त्रस्तोत्रम् सम्पूर्णम्।